వందే వందారు మందారమిందిరానందకందలం అమందానంద సందోహ బంధురం సింధురాననం అంగం హరేః పులకభూషణమాశ్రయంతీం భృంగాంగనేవ ముకుళాభరణం తమాలం అంగీకృతాఖిల విభూతిరపాంగలీలా మాంగళ్యదాస్తు మమ మంగళదేవతాయ ముగ్ధా ముహుర్విదదతి వదనే మురారే ప్రేమ ప్రపా ప్రణిహితాని గతాగతాని మాలాదృశోర్మధుకరీవ మహోత్పలేయ सा मे श्रियं दिशतु सागर संभवाय विश्वामरेन्द्र पद विभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दीवरोदर सहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिक पद्मनेत्रं भूत्यै भवेन्मम भुजङ्गचयाङ्गनाय कालाम्बुदालिललितोरतिकैटभारे धाराधरे स्फुरति यातडिदङ्गनेव मातुः समस्त जगतां महनीयमूर्तिः भद्राणि मे द्विषतु भार्गवनन्दनाय बाह्यान्तरे मुरजितश्रितकौस्तुभेय हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय प्राप्तं पथं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुसूदिनि मधुमाधिनि मन्मथेन मय्याप्यते तदिह मन्धरमीक्षणार्थं मन्दालसं चमकरालय कन्यकाय दद्याद्दयानुपवनो द्रविणाम्बुधारामस्मिन्न किञ्चन विहङ्ग शिशो विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाः इष्टाविशिष्टमथयोऽपि नराय यार्द्राग् दृष्टास्त्रिविष्टपपथं तुलभं भजन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषिष्ट मम पुष्करविष्कराय गीर्देवतेति गरुडध्वज सुन्दरीति शाखम्भरेति सतिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मी कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु काञ्च्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरितहरणोद्यतानि मामेव मातरनितं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिसेवकस्य सकलार्थसम्पदां सन्तनोति वचनाङ्गमानसै त्वां मुरारि हृदयेश्वरीं भजे सरसि जनयने सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं दिग्धस्थिभिः कनककुम्भमुखावसृष्टां स्वर्वाहिनीं विमलचारु जलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेषः लोकाधिनाथगृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयाय बिल्वाटवी मध्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्भोरुहपाणि पद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनपाणिना ललाटे लिखितामक्षरपङ्क्तिमस्तजन्तो परिमार्जय मातरं घृणाते धनिकद्वारनिवास दुःखदोग्ध्रीम् अम्भोरुहं जन्मगृहं भवत्या वक्षस्थलं भर्तृगृहं मुरारे कारुण्यतः कल्पय पद्मवासे
लीलागृहं मे हृदयारविन्दं स्तुवन्ति ये स्तुतिभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिकां गुरुतरभाग्यभाजिनो भवन्ति ते भुविबुधभाविताशयायाः सुवर्णधारास्तोत्रं यत्शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरतमो भवेत् इति श्रीमच्छङ्कराचार्यविरचितं श्रीमच्छङ्करभगवत्कृतं कनकधारास्तवं सम्पूर्णम्। ॐ ह्रीं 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 श्रीमहालक्ष्म्यै नमः।